ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्चितवोऽत्र कैत्रपरमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषभिः सक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेदि तन्मयतयो तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमदितिदीर्षदां तमोन्दं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायं धियं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभु निर्माय सेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ द्वाविंशतितमोऽध्यायः। मैत्रेय उवाच जनेषु प्रगृह्णते स्वेवं पृथुं पृथुलविक्रमं तत्रोपजग्मुर्मुनय चत्वारः सूर्यवर्चसः तां सुसिद्धेश्वरान् राजा व्योम्नोऽवतरतोर्चिता कौलोकान् पापान् कुर्वत्य सानुगोचष्टलक्षितान् तदर्शनोद्गतान् प्राणान् प्रत्यादित्सुरिवोधितः ससद्दस्यानुगो वैन्य इन्द्रियेषु गुणानिव गौरवाद्यन्द्रितः सभ्यः प्रश्रयातनकन्दरः विधिवत् पूजयाश्चक्रे गृहीताद्यर्हणाः सखान् तत्पादशौचः सलिलैर्मार् आर्जिदत्ताळगबन्धनः तत्र शीलवदामृतम् आचरन् मानयन्निव हाडकासन आसीनान् स्वधिष्णे शिवपाकवान् श्रद्धा संयम संयुक्तः प्रीतप्राकभवाग्रजान् पृथुरुवाच अको आचरितं किं मे मङ्गलं मङ्गलायनाक यस्य वो दर्शनं ह्यासीत् दुर्दर्शानां च योगिभिः किं तस्य दुर्लभतरम् इह लोके परत्र च यस्य विप्रा प्रसीदन्ति शिवो विष्णुश्च सानुगः नैव लक्षयते लोको लोकान् पर्यटतोऽपि तान् यथा सर्वदृशं सर्व आत्मानं येस्य हेतवः अदना अपि ते धन्या साधवो गृहमेदिनक यद्गृहाख्यघवर्याम्बुर्तृणभूमीश्वरावराक व्याळालयद्रुमा वैते पप्यरिक्ता किल सम्बदक यद्गृहास्तीर्थपादीय पादतीर्थविवर्जिताक स्वागतं वो द्विजश्रेष्ठा यद्व्रतानि मुमुक्षवक चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्न कुशलं नादा इन्द्रियार्थार्थवेदिनां व्यसनावान एतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामेषु नेष्यते कुशला कुशला यत्र सनन्दीमधिवृत्तयः तदकं कृतविश्रम्भः सुहृदो वस्तवस्विनां सम्पृच्छे भव एतस्मिन् क्षेमकेनाञ्जसा भवेत्
व्यक्तमात्तवतात्माना भगवानात्मभावनः स्वानामनुग्रहातेयं सिद्धरूपी चरत्यजः। मैत्रेय उवाच पृदोस्तत्सूक्तमाकर्ण्य सारं सुष्टुमिदं मधुः स्मयमान इव प्रीत्या कुमारप्रत्युवाचः। सनत्कुमार उवाच साधु पृष्टं महाराज सर्वभूतहितात्मनां भवदा विदुषा चापि साधूनां मदिरीदृशी सङ्गमः खलु साधूनाम् उभयेषां च सम्मदः यत् सम्भाषण सम्प्रश्नः सर्वेषां वितनोति च अत्येव राजन् भवदो मधुद्विषः पादारविन्दस्य गुणानुवादने रतिर्दुरापा विदुदोति नैष्टिकी कामं कषायं मलमन्दरात्मनः शास्त्रेष्वियानेव सुनिश्चितो नृणां क्षेमस्य सद्रग्विमितेषु हेतुः असङ्ग आत्मव्यतिरिक्त आत्मनि दृढारतिर्ब्रह्मणि निर्गुणे च यां सा श्रद्धया भगवद्धर्मचर्यया जिज्ञासयाध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवकदया पुण्यया च अर्थेन्द्रियारामः सङ्गोष्ठ्यतृष्णया तत्सम्मदानाम परिग्रहेण च विविक्तरुच्या परितोष आत्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंस्य चर्यया स्मृत्या मुकुन्दाचरिताग्रसीदुना यमैरामैर्नियमैश्चर्यनिन्दया निरीहया द्वन्द्वतिदीक्षया च हरेर्मुहुत्सत्तत्परकर्णपूर गुणाभिधानेन विजृम्भमाणया भक्त्याख्यसङ्गसदस्यत्यनात्मनि स्यान्निर्गुणे ब्रह्मणि चाञ्जसारथिः यदा रतिर्ब्रह्मणि नैष्टिकी पुमा आचार्यवान् ज्ञानविरागहंससा दहत्य वीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिवोतितोऽग्निः दग्धाशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचेष्टते परात्मनोर्यद्वदानं पुरस्तात् स्वप्ने यदा पूरुषस्त्वद्विनाशे आत्मानमिन्द्रियार्थं च परं यदुभयोरपि सत्याशय उपादौ वैपुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जलादावधि पूरुषः आत्मनश्च परस्यापि विदां पश्यति नान्यदा इन्द्रियैर्विषयाकृष्टैराक्षिप्तं ध्यायतां मनः चेतनां हरते बुद्धेः स्तम्भः सत्तोऽयमिव ह्रदात् भ्रश्यत्यनुस्मृतिश्चित्तं ज्ञानभ्रंशस्मृतिक्षये तद्रोधं कवयः प्राहुर् आत्मापह्नवमात्मनः नादः परतरो लोके पुंसः स्वार्थव्यतिक्रमः यदद्यन्यस्य प्रेयस्त्वम् आत्मनः स्वव्रतिव्यतिक्रमात् अर्थेन्द्रियार्थाभिध्यानं सर्वार्थात्महमो नृणां भ्रंशितो ज्ञानविज्ञानां देवनाविशति मुख्यतां न कुर्यात् कर्किचिन् सङ्गं तमस्तीव्रं त्रिषु धर्मार्थकाममोक्षाणां यदत्यन्तविघातकं तत्राभिमोक्ष एवार्थ आत्यन्तिकतयेष्यते त्रैवर्ग्योऽर्थो यदो नित्यं कृदान्तभयसंयुतः परे परे च ये भावा गुणव्यधिकरादनु न तेषां विदध्ये क्षेमम् ईश विद्वंसिदाशिषां तत्त्वं नरेन्द्र जगदामदत्तस्तूषां च देहेन्द्रियासु दीक्षणात्मभिरावृतानां यक्षेत्रविप्तपदया कृतिभिक्ष्वगाभिः प्रत्यक्षकास्ति भगवांस्तमवेहि सोम्नि यस्मिन्निदं सदसदात्मतया विभाति माया विवेक विदुधिस्रजिवाहि बुद्धिः तं नित्यमुक्तपरिशुद्ध विबुद्ध तत्त्वं प्रत्युक्थ कर्म कलिल प्रकृतं प्रपद्ये यत्पादपङ्कजपलाश विलास भक्त्या कर्माशयं ग्रथितमुद्ग्रन्थयन्ति छन्दः तद्विन्न रिक्तमतयो यतयोऽपि रुद्ध स्रोतो गणास्तमरणं गजवासुदेवं कृच्छ्रो महानिक भवार्णमवप्लवेशां षड्वर्गनक्रमसुखेन तिथिशिरशन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्क्रिं कृत्वो रूपं व्यसनमुत्तरदूस्तराणं मैत्रेय उवाच स एवं ब्रह्मपुत्रेण कुमारेणात्ममेधसा दर्शितात्मगतिः सम्यक् प्रशस्योवाच तं नृपः राजोवाच
कृतो मेऽनुग्रहः पूर्वं हरिणार्थानुकम्पिना तमापादयितुं ब्रह्मन् भगवन् यूयमागताः निष्पादितश्च कार्त्स्येन भगवद्भिर्ग्यन्नालुभिः साधुश्चिष्टं हि मे सर्व आत्मना सह किं वदे प्राणाधारा सुधा ब्रह्मन् गृहाश्च सपरिच्छदाः राज्यं महीकोश इति सर्वं निवेदितं सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं ददाति च तस्यैवानुग्रहेणान्नं भुञ्जते क्षत्रियादयः यैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्त्वभद्रकरुणा स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रं मैत्रेय उवाच त आत्मयोगपदय आदिराजेन पूजिताः शीलं तदीयं शंसन्दः के भुवं निश्यततां नृणां वैन्यस्तु दुर्यो महतां संस्थित्याध्यात्मशिक्षयाम् आप्तकामभिवात्मानं मेनतात्मात्मन्यवस्थितः कर्माणि च यदा कालं यदा देशं यदा बलं यदोचितं यदा वित्तम् अकरोत् ब्रह्मसात्कृतं बलं ब्रह्मणि विन्यस्य निर्विसङ्गसमाहितः कर्माध्यक्षं च मन्वान आत्मानं प्रकृते परं गृहेषु वर्तमानोऽपि स साम्राज्यश्रियान्वितः नाससज्जेन्द्रियार्थेषु निरहं मदिर्कवद् एवमध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पञ्चाशिष्यात्मसम्मदान् विजिच्वात्ताश्वं धूम्रकेशं हर्यश्चं द्रविणं वृकं सर्वेषां लोकपालानां दद्दारैकपृदुर्गुणान् गोपीताय जगत्सृष्टेः काले स्वे स्वेच्युतात्मकः मनोवाग्वृत्तिभिः सौम्यै गुणैर्संरञ्जयन् प्रजाः राजेत्यदान्नामधेयं सोमराज इवापरः सूर्यवद्विसृजन् गृह्णन् प्रदपं च भुवो वसुः दुर्दश्च सेवाग्निर्महेन्द्र इव दुर्जयः तिदीक्षया दरित्रीव दौरिवाभीष्टदो नृणां वर्षति स्म यदा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोध तत्त्वेन चलराडिव धर्मराडिव शिक्षायाम् आश्चर्ये हिमवानिव कुबेर इव कोशाढ्यो गुप्तार्थो वरुणो यथा मादरिष्वेव सर्वात्मा बलेन सह सौजसाम् अविशहत्यतया देवो भगवान् भूधराडिव कन्दर्प इव सौन्दर्ये मनस्वी मृगडाडिव वात्सल्ये मनुवर्णीणां प्रभुत्वे भगवानजः बृहस्पतिर्ब्रह्मवादे आत्मवत्वे स्वयं हरिः भक्त्या गोकुरु विप्रेषु विश्वक्सेनानुवर्तिषु ह्रियप्रशयशीलाभ्याम् आत्मतुल्यपरोद्यमे कृतोदग्वीतया पुंभिर्त्रैलोक्य तत्र तत्रः प्रविष्टकर्णरन्ध्रेषु स्त्रीणां राम सदामिव इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे प्रद्रुतचरिते द्वाविंशतितमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते थैंक यू।